ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुस्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। सर्वप्राणिकर्म फलोपादान अधिष्ठानभूतान् चतुर्लोकान् सृष्ट्वा ईश्वरः चतुरः इति द्वितीय बहुवचनं, चत्वारः प्रथमा विभक्ति, चतुरः इति द्वितीय विभक्ति। चतुरः लोकान् सृष्ट्वा सः ईश्वरः पुनरेव ईक्षत। किं कर्तुम् इमेनु ते अम्भप्रभृतयः मया सृष्टाः लोकाः। इमे लोका इमेनु लोकाः इत्येतावत् मन्त्रे अस्ति, किन्तु भाष्यकारेण योजितम् इमेनु लोकाः सन्ति किन्तु लोकमात्राः सन्ति इति तत्र तात्पर्यम्। इमेनु लोकाः नु इत्युक्ते इमे हि लोकाः, किन्तु अत्र भाष्यकारैर्योजितम् इमे लोकमात्राः सन्ति। तर्हि किं लोकमात्राश्चेत् परिपालयितृवर्जिताः। लोकमात्राः सन्ति, लोकाः एव सन्ति, किन्तु परिपालकरहिताः, परिपालयितृवर्जिताः, अत एव विनश्येयुः। परिपालकरहितः लोकः अव्यवस्थितो भवति, व्यवस्थापकरहितत्वात्। अत एव व्यवस्थापकाः अपेक्षिताः इति। तस्मादेषां रक्षणार्थम् इत्युक्ते निर्वहणार्थं, व्यवहारार्थं लोकपालान् सृजै इति अवोचत्। लोकपालाः के ते? तस्मात् तेषां रक्षणार्थं लोकानां पालयितॄन् सृजे अहम् इति। लोकानां पालयितॄन् अहं सृजामि इत्यर्थः। एतावत्पर्यन्तं पठितम्, अग्रे पठामि। एवमीक्षित्वा ಅಂದರೆ लोकपालानां सृष्ट्यर्थम् एवं कृतवान्। किं कृतवान्? एवमीक्षित्वा स अद्भ्यः एव, मन्त्रं पठामि। सो अद्भ्यः एव पुरुषं समुद्धृत्य अमूर्छयत्। अद्भ्यः एव, अद्भ्यः इत्युक्ते अभ्यः एव समुद्धृत्य। अद्भ्यः इत्युक्ते पूर्वन्तु अम्बः इत्यादि चत्वारो लोकाः सृष्टाः। अम्बः, मरीचिः, मरः आपः इति। मरम् आपः, मरः आपः इति। अत्र अद्भ्यः एव इति अप्रधानेभ्यः एव पञ्चभूतेभ्यः। अत्र पश्य, यत्र एकः एव शब्दः उच्यते तदुपलक्षणार्थम् उक्तमिति मत्वा पञ्चभूतानि गृहीतव्यानि। अत एव अद्भ्यः इत्युक्ते अप्पिति प्रधानतया उच्यते। आपः प्रधानतया उच्यन्ते। तदुपलक्षणेन उपलक्षितानि सर्वाणि पञ्चभूतानि गृहीतव्यानि। अत एव पञ्चभूतेभ्यः अम्बप्रभृतीन् सृष्ट्वा तेभ्यः एव इत्यर्थः। तर्हि अम्बः प्रभृतीन् लोकान् सृष्ट्वा तेभ्यः एव लोकेभ्यः इत्यर्थः। तेभ्यः एव लोकेभ्यः किमसृजत्? पुरुषः, पुरुषं समुद्धृत्य। पुरुषः कः? विराट् पुरुषः। परमात्मापि पुरुषः उच्यते। पुरुषशब्दः मनुष्यः भवति। पुरुषशब्दः सांख्यप्रक्रियायाम् आत्मा भवति। प्रकृतिः पुरुषो न भवति। तत्र पुरुषप्रकृतिभेदः इत्युक्ते सांख्यप्रक्रियायां पुरुषशब्देन आत्मा भवति। मीमांसकाप्रसङ्गे पुरुषशब्देन मनुष्यो जीवः भवति। वेदान्तसन्दर्भे पुरुष इत्युक्ते परमात्मा एव, पूर्णपुरुषः। पूर्णत्वात् पुरुषः इति परमात्मा एव भवति। अत्र पुरुषः इत्युक्ते विराट् पुरुषो भवति। पश्य, पुरुषशब्दस्य कथं नानार्थाः भवन्ति। पुरुषशब्दस्य प्रकृत्या भिन्नः विलक्षणः
चैतन्यरूप आत्मा इति सांख्यप्रक्रियायां। मीमांसकप्रक्रियायां पुरुष इत्युक्ते जीवः पुरुषः इति, मनुष्यः, न तु प्राणी इति, न तु पशुपक्षादयः, किन्तु मनुष्यमात्रः इति। वेदान्तसन्दर्भे पुरुषः इत्युक्ते परमात्मा इति। अत्र पुरुषः इत्युक्ते विराट् पुरुषः पुरुषं पुरुषाकारं शिरः पाण्यादिमन्तं समुद्धृत्य, पुरुषं पुरुषाकारं शिरः पाण्यादिमन्तं समुद्धृत्य, पुरुषं समुद्धृत्य, पुरुषः कः? पुरुष आकारम् अत्र वदति। पुरुषः इत्युक्ते पुरुष आकारः, पुरुष आकारः कः? शिरः पाण्यादिमान्, पाणी इति हस्तः, हस्तपादादयः, शिरः पाण्यादिमन्तं समुद्धृत्य, समुद्धृत्य ಅಂದರೆ ಅದ್ಭ್ಯಃ ಸಮುದಾಯः, ಅದ್ಭ್ಯः ಇತ್ಯುಕ್ತೆ ಪಂಚಭೂತೆಭ್ಯः, ಪಂಚಭೂತೆಭ್ಯः ಮನುಷ್ಯರೂಪಂ ಸಮಾದಾಯ ಸಮುಪಾದಾಯ, ಉದ್ಧರಣಂ ನಾಮ ಉಪಾದಾನಂ, ಉದ್ಧರಣಂ ಇತ್ಯುಕ್ತೆ ತತಃ ಉದ್ಧರಣಂ ಇತ್ಯುಕ್ತೆ ಸಮುಪಾದಾನಂ ಅಂದರೆ ಶೇಪಿಂಗ್ ಎಂದರ್ಥ, ಆಕಾರಂ ಕೃತ್ವಾ ಇತ್ಯರ್ಥಃ. ಸೊ ಅದ್ಭ್ಯಃ ಸಮುಪಾದಾಯ ಇತ್ಯುಕ್ತೆ ಮೃತ್ಪುಂಡಮಿವ ಕುಲಾಲ ಪೃಥಿವ್ಯಾಃ. समुपादानम् इति यदुक्तम्, उपादानस्य अर्थं भाष्यकारः एव स्पष्टीकरोति। समुपादानम् इत्युक्ते कुलालः, कदाचित् शब्दस्य अर्थः विव्रियते, कदाचित् शब्दस्य अर्थः सरलशब्दैरपि वक्तुं न शक्यते चेत् कश्चित् दृष्टान्तः दीयते। एवं व्याख्यानशैलीं पश्य। व्याख्यानं कठिनशब्दस्य सरलशब्दैः वर्णनं क्रियते, कठिनशब्दः सरलशब्देन वर्णनं क्रियते, तदपि न शक्यते चेत् कश्चन दृष्टान्तः दीयते। दृष्टान्तः कथं? यथा मृत्पिण्डमिव कुलालः पृथिव्याः, कुलालः पृथिव्याः मत्, अत्र अन्वयः कार्यः। भाष्यकारस्य भाष्ये यद्यपि भाषा सरला, अन्वयकाठिन्यमस्ति, अन्वयः कर्तव्यो भवति। अत्र पश्य, मृत्पिण्डमिव कुलालः पृथिव्याः, कुलालः पृथिव्याः मृत्पिण्डं यथा उद्धरति समुपाददाति। कुलालः कः? कुम्भकारः। कुलालः कुम्भकारः पृथिवीं गृहीत्वा, मृदं, पृथिवी इत्युक्ते मृत्तिकां गृहीत्वा मृत्तिकातः मृत्पिण्डं, पिण्डाकारं, पिण्डमित्युक्ते कः? आकारः, पिण्डाकारं करोति। तत्र मृद् भवति, मृत् इत्युक्ते पृथिवी, पृथिवीतः मृत्तिकां कथम् उत्थापयति? पिण्डाकारेणैव। यदा हस्तेन गृह्णाति तत् पिण्डाकार एव भवति, हस्तेन यदा उद्धरति पिण्डाकारमेव भवति। ಅಂದರೆ ಪಿಂಡ ಇತ್ಯುಕ್ತೆ ಮುದ್ದೆ ಎಂದು ಹೇಳ್ತೀವಲ್ಲ ಹಾಗೆ. ತಥಾ ಅಂದರೆ ಪಶ್ಯ, पृथिवी एकः, पृथ्वीतः हस्तेन यदा गृह्णाति तत् मुद्दे आकारं, पिण्डाकारो भवति। पिण्डाकार इत्युक्ते किमुच्यते? लड्डु इति वदन्ति। लड्डु इति पिण्डमेव, पिण्ड एव, लड्डु इत्युक्ते पिण्ड एव, संस्कृते पिण्डमेव। सो पिण्डाकारं भवति। पिण्डाकारम् आनीय तत् चक्रोपरि निधाय चक्रं चालयन् हस्तेन तस्य घटादि आकारं सृजति। सो पृथिव्याः आकारत्रयमस्ति। आदौ पृथिवीरूपेण, द्वितीयश्च पिण्डाकारेण, तृतीयश्च घटाद्याकारेण। एवं किल? अनेन दृष्टान्तेन उच्यते आदौ पञ्चभूतानि, पृथिवीवत् पञ्चभूतानि भवन्ति। यदा हस्तेन ईश्वर गृह्णाति तदा पिण्डाकारं गृह्णाति, तदा विराट् रूपो भवति। पिण्डाकारं तु सामान्याकारं, पिण्डाकारात् घटो वा किमपि इष्टिका वा यत्किमपि स्रष्टुं शक्यते। पिण्डाकारं मध्यमरूपं, पृथ्वीतः पिण्डाकारं भूत्वा ततः घटाद्याकारं धारयति।
अतएव मृत्पिण्डमिव कुलालः पृथिव्याः आदौ पिण्डम् इति वदति, पिण्डाकारम्, अनन्तरं घटाद्याकारं करोति। मध्यम आकारः विराट् पुरुषः। पंचभूतेभ्यः विराट् पुरुषः सृज्यते। विराट् पुरुषात् अन्ये मनुष्याः, अष्टदिक्पालकाः मनुष्याः, विविध ऋषयः सर्वेपि अन्ये सर्वेपि देवाः मनुष्याः सर्वेपि जीवाकारं, जीवानाम् आकारं जायते। अद्भ्यः समुपादाय इत्यनेन मृत्पिण्डमिव कुलाल पृथिव्याः अमूर्छयत्। अमूर्छयत् इत्युक्ते संपिण्डितवान् स्वावयव संयोजनेन इत्यर्थः। ಅಂದರೆ पिण्डाकारमिव यथा कुलालः पृथिव्याः सकाशात् उत्थाय मृदुत्थाय पिण्डाकारं करोति। हस्तेन पिण्डाकारं करोति चेत् हस्तेन वा अथवा किमुच्यते किमपि पात्रेण वा नेतुं शक्यते। अतएव हस्तेन गृहीत्वा पिण्डाकारं करोति। एवं तथैव पंचभूतेभ्यः उत्थाय अमूर्छयत्। सामान्यವಾಗಿ मूर्छा इत्युक्ते न जाने मूर्छा शब्दस्य को अर्थः। मूर्छा इत्युक्ते किमुच्यते प्रज्ञानाशः एवं किल, प्रज्ञारहितो भवति इत्येव अर्थः। अत्र धातुपाठं पश्यामि। धातुपाठः अस्ति किम्? धातुपाठः न दृश्यते कुत्रचित्। अत्रैव अस्ति। धातुपाठो नास्ति। मूर्छनशब्दस्य अर्थः किमपि अन्यदस्ति किम् इति द्रष्टुमिच्छामि। ಸಾಮಾನ್ಯವಾಗಿ ಮೂರ್ಛಾ ಇತ್ಯುಕ್ತೆ ಪ್ರಜ್ಞಾರಹಿತಃ. ಕರೆಕ್ಟ್. ಅಮೂರ್ಛತ್ ಅಂದರೆ ಲಕ್ಷಾರ್ಥಂ ಗ್ರಹೀತುಂ ಶಕ್ಯತೆ. ಲಕ್ಷಾರ್ಥಃ ಅಮೂರ್ಛತ್ ಇತ್ಯುಕ್ತೆ. ಮೂರ್ಛಾ ಇತ್ಯುಕ್ತೆ ಕೋ ಅರ್ಥಃ? ಪ್ರಾಣಂ ತ್ಯಕ್ತ್ವಾ ಆಕಾರ ಮಾತ್ರಂ ಅವಶಿಷ್ಯತೆ. ಮೂರ್ಛಾ. ಅಯ್ಯೋ, ಆ ಧಾತುಪಾಠ ಇಲ್ಲ, ಇನ್ನೊಂದು ಧಾತುಪಾಠಂ ಪಶ್ಯ. ಮೂರ್ಛತ್. ಆ ಧಾತುಪಾಠ ಸಿಕ್ಕಿದ್ದರೆ ಆಗುತ್ತಿತ್ತೆ, ಎಲ್ಲೋ ಹೋಯಿತು. ಮೂರ್ಛಾ ನೈನ್ತ್ ಪೃಷ್ಠೆ ಪಶ್ಯಾಮಿ. ಮೂರ್ಛಾ ಶಬ್ದಸ್ಯ ಅರ್ಥಃ ಮೋಹಸಮುನ್ನತಿ, ಮೋಹಸಮುಚ್ಛ್ರಾಯಯೋಃ. ಮೋಹಸಮುಚ್ಛ್ರಾಯಯೋಃ. ಸಮುಚ್ಛ್ರಾಯಃ ಅಂದರೆ ಉಚ್ಛ್ರಾಯಃ ಇತ್ಯುಕ್ತೆ ಉನ್ನತಿ, ಸಮುನ್ನತಿ. ಅರೆ, ಇಲ್ಲಿಂದ ನನ್ನ ಧಾತುಪಾಠ ಇತ್ತೆ, ಏಕೆ ತೆಗೆದುಬಿಟ್ಟೆ? ಅತ್ರ ಅಸ್ತಿ ಲಬ್ಧಃ. ಧಾತುಪಾಠೋ ಲಬ್ಧಃ. ಅಮ್ಮಯ್ಯ, ಕ್ಷಣಂತಿಷ್ಠ. ಧಾತುಪಾಠಂ ಗೃಹೀತ್ವಾ ತತಃ ಧಾತುಕಾರಿಕಾ. ಯದ್ಯಪಿ ಧಾತುಪಾಠೆ ಸರ್ವೇ ಅರ್ಥಾಃ ನ ದೀಯಂತೆ. धातुपाठस्य केवलम् उपलक्षणार्थम् एको वा अर्थो द्वौ वा अर्थौ दीयन्ते. आकारनिर्माणम् इति अर्थो अस्ति किम् इति पश्यामि. मूर्छा मुड् मूल मुः मृग. मूर्छा इत्युक्ते मोहसमुच्छ्राययोः. मूर्छित होना, मोहित होना, ज्ञानरहित होना, बढ़ना, एवमेव अस्ति. అంటే मोहितः इत्युक्ते मोह इत्युक्ते विवेकरहितः, प्रज्ञारहितः. जाग्रत प्रज्ञारहितो भवति, यथा निद्रितो भवति तथा. तत् मोहः इत्युक्ते मोहमाप्नोति इत्युक्ते विवेकरहितो भवति, प्रज्ञारहितो भवति, एक अर्थः. उच्छ्रायः इत्युक्ते उन्नतिप्रापणम्, उन्नतिप्राप्तिः. वर्धते उन्नति प्राप्नोति. अत्र वर्धते उन्नति प्राप्नोति इति न युज्यते.
एवमेव वदामि। अत एव मूर्छयति इत्युक्ते भाष्यकारेण दत्तः अर्थः सम्पिण्डितवान् इत्येव अर्थः। पिण्डाकारं कृतवान् इति। सम्पिण्डयति, पिण्डयति इत्युक्ते स्क्वीजिङ्ग्, एवं किल। हस्तेन पिण्डयति, हस्तेन पिण्डयति इत्युक्ते तत्र विविध अवयवान् अवयवान् करोति अवयवान् जनयति इत्यर्थः। तत्र मृत्तिकां गृहीत्वा स्वावयवसंयोजनेन अवयवान् संयोजयति इत्युक्ते न तु बाह्यात् संयोजयति इति नार्थः। तत्रैव अवयवान् निर्माति, तत्रैव अवयवान् निर्माति। अस्तु, सो तमभ्यतपत् मन्त्रम्, आगामि मन्त्रं पठामि। तत्र भाष्यं पठ। पिण्डं पुरुषविदमुद्दिश्य अभ्यतपत्। पिण्डं तम् इति शब्दः तत्र अपेक्षितः, लुप्तः इति भाति। तम् इति शब्दः भाष्ये विराट् पुरुषात् देवतानाम् उत्पत्तिः इत्यस्ति शिरोनाम। ततः परं 25 संख्या अस्ति। ततः परं तत्र रिक्तस्थानं दृश्यते, तत्र तम् इति अपेक्षितः शब्दः। तम् इत्युक्ते पिण्डं पुरुषविधम् उद्दिश्य। मंत्रे पश्चात् तमभ्यतपत्। तत्र शब्दार्थे वा अन्वयार्थे वा भाष्यार्थे वा नास्ति विशेषः। अतएव पठावः। अन्वयं पश्य। आदौ तं पुरुषाकारपिण्डम् ईश्वरः अभ्यतपत्। अभ्यतपत् इत्युक्ते संकल्पितवान्। मूलमन्त्रं पश्य। तमभ्यतपत्। तम् इत्युक्ते अत्र पुरुषाकारपिण्डं, पुरुषाकारपिण्डः इत्युक्ते विराट् रूपः। पुरुषाकारपिण्डम् ईश्वरः अभ्यतपत् संकल्पितवान्। भाष्यं पश्य। तं पिण्डं पुरुषविदम् उद्दिश्य, पुरुषाकारमुद्दिश्य अभ्यतपत्। तदभिज्ञानं तप इत्युक्ते तप आलोचने। अभितापः इत्युक्ते अभितापम्, अभ्यतपत् इत्युक्ते अभितापम् अकरोत्। अभितापः इत्युक्ते अभिध्यानम्, अभिध्यानम् इत्युक्ते संकल्पं कृतवान् इत्यर्थः। अस्तु, यस्य तत्र तपशब्दस्य ज्ञानार्थः ध्यानार्थः कथं भवति इत्युक्ते यस्य ज्ञानमयं तपः इति मुण्डक इति श्रुतेः इत्यादि श्रुतेरनुगुण्येन अत्र तपशब्दस्य अर्थः ध्यानम् अथवा ज्ञानं कर्तुं शक्यते इत्यर्थः। विचारं कृत्वा अनन्तरं मन्त्रं पठामि। तस्याभितप्तस्य मुखं निरभिद्यत यथाण्डम्। तस्य अभितप्तस्य, तस्य अन्वयं पश्य। तस्य इत्युक्ते तस्मात् अभितप्तस्य। तस्य अभितप्तस्य एतयोरुभयोः शब्दयोः विभक्तिः परिणेया। विभक्तिं विपरिणम्य पञ्चमविभक्ति प्रापयितव्या। एवं विभक्तिपरिणामः तत्र अपेक्षितः। यत्र अपेक्षितः विभक्तिपरिणामः क्रियते, सर्वैर्व्याख्यानकारैः क्रियते। यत्र अपेक्षितः। तस्य अभितप्तस्य इति उभयोः शब्दयोः अर्थः तस्मात् अभितप्तात्। अभितप्तः ध्यानं, तस्मात् अभिध्यातात् इत्यर्थः। यथा अंडं भवति तथा मुखं निरबध्यत। यथा अंडं भवति तथा मुखं निरभिद्यत इत्युक्ते निर्भिद्यते इति उत्पद्यते, उदपद्यत इत्यर्थः। भाष्यं पठामः। तस्य अभितप्तस्य, तस्य ईश्वरसंकल्पेन तपसा अभितप्तस्य पिण्डस्य।
तस्य इत्युक्ते ईश्वरसङ्कल्पेन तपसा अभितप्तस्य पिण्डस्य, तपसा अभितप्तम् इत्युक्ते तपसा ध्यानेन सङ्कल्पितस्य पिण्डस्य, ध्यानेन ध्यातः, ध्यानेन अभिसङ्कल्पितस्य पिण्डस्य किमभूत्? मुखं निरभिद्यत, मुखं निरभिद्यत, मुखाकारं निरभिद्यत। मुखाकारं सुशिरं, मुख इत्युक्ते न तु मुखशब्दस्य द्वौ अर्थौ सः। हास्यम् इत्युक्ते वचनं, येन भाष्यते तन्मुखं, तत् सर्वमपि मुखं भवति। यत्र नेत्रादयः सन्ति सर्वमपि मुखं भवति। अत्र पश्य, संस्कृते उभयोरपि एक एव शब्दः। मुखमित्युक्ते हास्यं भवति, भाषण किमुच्यते जिह्वास्थानं मुखं भवति, किन्तु सर्वमपि मुखं भवति। अत्र सुशिरमेव इति विशेषतया वदति भाष्यकारः। मुखमित्युक्ते मुखाकारम् इत्युक्ते सुशिरम् इति। सुशिरम् अजायत मुखम। ईश्वरसङ्कल्पेन तपसा अभितप्तस्य पिण्डस्य मुखं निरभिद्यत। मुखं निरभिद्यत इत्युक्ते मुखाकारं सुशिरम् अजायत। यथा पक्षिणः अंडं निर्भिद्यते एवं, यथा पक्षिणः अंडं निर्भिद्यते, यथा पक्षिणः अंडं निर्भिद्यते इत्युक्ते उत्पद्यते। भिद्यते इति भेदं प्राप्नोति, भिन्नं भवति इति भिद्यते, तथैव निर्भिद्यते। अंडं निर्भिद्यते, पक्षिणः सकाशात् यथा अंडम् उत्पद्यते तथा पंचभूतात् अयम् ईश्वरः, अल्ल ईश्वरात् उत्पद्यते न, अर्थवाग्ता इल्ल। विराट पुरुषात् देवतानाम् उत्पत्तिः अंद्रे विराट पुरुषं ध्यात्वा विराट पुरुषात् लोकपालान् सृजति। अतएव सुशिरम् इत्युक्ते अंडम्, अंडवत् इति। अंडं निर्भिद्यत इत्युक्ते अंडवत् इति। मुखं निर्भिद्यत अंद्रे मुखं निर्भिद्यत इत्युक्ते अंडवत् इति। अंडवत् मुखं निर्भिद्यत, पक्षिणः अंडवत्। तत्र अन्वये एवं लिखा, तस्मात् अभितप्तस्य अभितप्तात् पुरुषात् इति वक्तव्यम्। तस्मात् अभितप्तात् पुरुषात् अंद्रे विराट पुरुषात् इति योजनीयं, तदैव अर्थः स्पष्टो भवति। पुरुषात् यथा अंडम् इत्युक्ते यथा पक्षिणः सकाशात् अंडम्, यथा पक्षिणः अंडं भवति, यथा पक्षिणः इति योजनीयम्। पक्षिणः सकाशात् अंडं भवति तथा मुखं निरभिद्यत। भवति इत्युक्ते यथा पक्षिणः सकाशात् अंडम् उद्भवति इति वक्तव्यं, न तु सामान्यतया भवति। यथा पक्षिणः सकाशात् अंडम् उत्पद्यते तथा मुखं निरभिद्यत इति वक्तव्यम्। एवं अर्थः स्पष्टो भवति। भाष्ये तथैव उक्तं, किन्तु तत् अन्वये तत् स्पष्टः अर्थः उक्तः। तस्य अभितप्तस्य अन्ये तस्मात् अभितप्तात् पुरुषात् इति। अभितप्तः कः? पुरुषः। अभितप्तात् पुरुषात् मुखं निरभिद्यत। मंत्रे किमस्ति? मुखं निरभिद्यत यथा अंडम्। अंद्रे मुखम् इत्युक्ते सुशिरं निरभिद्यत, यथा अंडं निष्पद्यते तथा इति। अंडं कः? अंडम् इत्युक्ते सामान्य अंडं। सामान्य अंडमिति पक्षिणः सकाशात् इति योजनीयं। यथा पक्षिणः सकाशात् अंडमुत्पद्यते
तथा मुखं निरभिद्यत इत्युक्ते स्पष्टार्थो अर्थः स्पष्टो भवति। अनन्तरं मन्त्रं पश्य। मंत्रे किमस्ति? मुखात् वाक् वाचो अग्निः नासिके निरभिद्येताम् एतद् वाक्यं। मुखात् वाक् वाचः अग्निः नासिके च निरभिद्येताम्। अस्य अर्थम् अन्वयार्थं पश्यामः। मुखात् वाग् वागुदपद्यत, वाचः मुखात् तस्य कः मुखः कः? मुखं किं? विराट पुरुषात् मुखं किं? तत् शरीरस्य स्थानम् इत्यर्थः। शरीरे कश्चन अवयवः इत्यर्थः। विराट पुरुषस्य शरीरे कश्चन अवयवः अस्ति, तत् मुखमुच्यते। तत् मुखात् किम् उत्पन्नं? वाक् उत्पद्यते। वाचः इत्युक्ते वाग् अभिमानी देवः। वाचः इत्युक्ते वाग् अभिमानी। वाचः किमुत्पद्यत? वाच अग्नि। अय्यो नो, मुखात् वाक् वाचो अग्निः। नो, वाक् अभिमानी देवात् इति वक्तव्यं। वाचः इति पंचमी खलु? देवात् इति भवेत्, तदेव वदामि। तदधिष्ठाता अग्निः ततो वाचः लोकपालः। भाष्यकारोऽपि इतोपि स्पष्टं न वदति। तदधिष्ठाता अग्निः ततो वाचः लोकपालः। वाचः सी लोकपाल शब्दः भाष्ये स्थितः। अग्निशब्दस्य विशेषणं किम्? कन्नड भाषायाम् अनुवादः किमस्ति? अत्र अस्ति किं? पठ। अदे सत्यं, यथा मया उक्तं। सी भाष्यकारस्य वचनं पश्य, तत् व्यामोहयति, स्पष्टमर्थं न बोधयति। सी तदधिष्ठाता अग्निः ततः वाचः उत्पद्यत निरभिद्यत इति वक्तव्यम्। नो, तस्मात् नो, भाष्यं पूर्णं पठामः आदितः। तस्माच्च निर्भिन्नात् मुखात् वाक्, तस्माच्च निर्भिन्नात् मुखात् वाक् उदपद्यत। वाक् इत्युक्ते कारणम् इन्द्रियं निरवर्तत। निरवर्तत इति जानासि? निर्वर्तते इत्यस्य भूतकालिकरूपं निरवर्तत। निरवर्तत ततो वाचः इति। आदौ ततो वाचः, आदौ मुखात् वागिन्द्रियम् उदपद्यत। वागिन्द्रियम् उत्पन्नं। ततः वाचः इत्युक्ते तत् वागिन्द्रियात् अग्निः उत्पन्नः। अग्निः ततो वाचः इत्युक्त्वा यो लोकपालशब्दः अग्निशब्दस्य विशेषणम्। अत एव लोकपालः अग्निशब्देन योजनीयः। तदधिष्ठाता अग्निः लोकपालः ततो वाचः इत्येवं वक्तव्यम्। तदधिष्ठाता इति कस्य अधिष्ठाता? तत् इति शब्दस्य कः अर्थः? तदिति तदधिष्ठाता इत्युक्ते तस्य अधिष्ठाता। तस्य कस्य? पूर्ववाक्यं पठ। इन्द्रिय सी पूर्ववाक्यं पठ। तस्माच्च निर्भिन्नात् मुखात् वाक्। वाक् करणम् इन्द्रियं निरवर्तत। मुखात् मुखं किं? विराट पुरुषे किमपि सुशिरमुत्पन्नं तन्मुखम्। विराट पुरुषे एकं सुशिरमिति छिद्रं। विराट पुरुषे सुशिरमुत्पन्नं, तत् सुशिरात् इन्द्रियमुत्पन्नं, वागिन्द्रियं। तदधिष्ठाता इत्युक्ते तस्य इन्द्रियस्य अधिष्ठाता। मुखस्य अधिष्ठाता अग्निः लोकपालः इति वक्तव्यम्।
तस्य मुखस्य अधिष्ठाता अग्निः लोकपालः ततो वाचः तस्मात् वाचः सकाशादेव तत् तस्मादित्यಲ್ಲ वाक् इति स्त्रीलिङ्गशब्दः अत एव तस्याः वाचः इति वक्तव्यम् तस्याः वाचः सकाशात् आ वाक्कुनिन्द इति तस्याः वाचः सकाशात् तस्याः अधिष्ठाता अग्निः लोकपालः आदौ सुषिरमुत्पन्नं सुषिरात् इन्द्रियमुत्पन्नं वागिन्द्रियं वागिन्द्रियस्य अधिष्ठाता लोकपालः अग्निः तस्मादेव तस्याः एव वाचः सकाशात् उत्पन्नः ಈಗ ಅರ್ಥವಾಯ್ತಾ ಕನ್ಫ್ಯೂಸ್ ಇದೆಯಾ ಓಕೆ ಸೊ ಅತ ಏವ ಮುಖಾತ್ ವಾಕ್ ವಾಚಃ ವಾಗಭಿಮಾನಿ ಅದೇ ವಾಚಃ ಇತ್ಯುಕ್ತೆ ವಾಚಃ ಸಕಾಶಾತ್ ಇತಿ ಮುಖಾತ್ ವಾಕ್ ವಾಚಃ ಸಕಾಶಾತ್ ವಾಗಭಿಮಾನಿ ದೇವಃ ಅಗ್ನಿಃ ಇತಿ ವಾಗಭಿಮಾನಿ ದೇವಃ ಅಗ್ನೇಃ ವಿಶೇಷಣಂ ನಮ್ಮ ಅನ್ವಯೇ ಪಶ್ಯ ವಾಗಭಿಮಾನಿ ದೇವಃ ಇತಿ ಅಗ್ನೇಃ ವಿಶೇಷಣಂ ವಾಗಭಿಮಾನಿ ದೇವಃ ಅಗ್ನಿಃ ನಿರಭಿದ್ಯತ ಅಂದರೆ ಆದೌ ಸುಷಿರಮುತ್ಪನ್ನಂ ಮುಖಂ ತತ್ ಸುಷಿರಾತ್ ವಾಕ್ ತದಭಿಮಾನ ದೇವತಾ ಚ ಉಭಯಮಪಿ ಸಹೈವ ಉತ್ಪನ್ನಂ ವಾಕ್ ಚ ವಾಗಿಂದ್ರಿಯಂಚ ತದಭಿಮಾನಿ ದೇವತಾ ಚ ಉಭಯಮಪಿ ಸುಷಿರಾದ್ ಉತ್ಪನ್ನಂ ಇತಿ ವಕ್ತವ್ಯಮಾಸೀತ್ ಲೋಕಪಾಲಃ ತಥಾ ನಾಸಿಕೆ ನಿರಭಿದ್ಯೇತಾಂ ತಥಾ ನಾಸಿಕೆ ನಿರಭಿದ್ಯೇತಾಂ ನಾಸಿಕಾಭ್ಯ ಪ್ರಾಣಾದ್ವಾಯು ನಾನೇ ತಪ್ಪು ಮಾಡಿದ್ದೀನಪ್ಪ ನಾಸಿಕೆ ನಿರಭಿದ್ಯೇತಾಂ ನಾಸಿಕಾಭ್ಯಾಂ ಪ್ರಾಣಾದ್ವಾಯು ಅಲ್ಲಿ ಸೆಂಟೆನ್ಸ್ ಇರಬೇಕಪ್ಪ ನನ್ನ ತಪ್ಪಾಯ್ತು ಅಲ್ಲಿ ಸಿ ಅಗ್ನಿ ಅಲ್ಲಿ ಫುಲ್ ಸ್ಟಾಪ್ ಇರಬೇಕು ಪೂರ್ಣ ವಿರಾಮ ನಾಸಿಕೆ ನಿರಭಿದ್ಯೇತಾಂ ಅತ್ರ ಅಲ್ಪವಿರಾಮ ಕಾಮೈವ ಭವೇತ್ ತದೇಕಮೇವ ವಾಕ್ಯಂ ನಾಸಿಕೆ ನಿರಭಿದ್ಯೇತ ನಾಸಿಕೆ ಕಸ್ಮಾತ್ ವಿರಾಟ್ ಪುರುಷಾತ್ ಆದೌ ಮುಖನ್ನಿರಭಿದ್ಯತ ಇತ್ಯುಕ್ತಂ ಕಿಲ ತಥಾ ನಾಸಿಕೆ ನಿರಭಿದ್ಯೇತಾಂ ನಾಸಿಕಾಭ್ಯ ಪ್ರಾಣಾದ್ವಾಯು ಅತ್ರ ಪೂರ್ಣವಿರಾಮ ದಿಸ್ ಪುಟ್ ಟುಗೆದರ್ ಒನ್ ಸೆಂಟೆನ್ಸ್ ದೆನ್ ಅಕ್ಷಿಣೇ ನಿರಭಿದ್ಯೇತಾಂ ಅಕ್ಷಿಭ್ಯಾಂ ಚಕ್ಷು ಆದಿತ್ಯಃ ಅತ್ರ ಏಕಂ ವಾಕ್ಯಂ ನಾನು ಹೇಗೆ ಅರ್ಥ ಮಾಡ್ಕೊಂಡಿದ್ದೇನೋ ತಪ್ಪಾಯಿತು ನೋಡಿ ಸಿ ಮಂತ್ರೇ ಅನ್ವಯಃ ಏವ ನ ಭವತಿ ಮಂತ್ರೇಣ ಕಸ್ಮಾತ್ ಕಿಮುತ್ಪನ್ನಂ ಸರ್ವಂ ಕಿಮುಚ್ಯತೆ ವ್ಯಾಮೋಹ ಏವ ಜಾಯತೆ ಕಸ್ಮಾತ್ ಕಿಮುತ್ಪನ್ನಂ ಇತಿ ವ್ಯಾಮೋಹ ಏವ ಜಾಯತೆ ಸ್ಪಷ್ಟಂ ನ ಜ್ಞಾಯತೆ ಏವ ಅನ್ವಯೇ ಕೃತೆ ಏವ ಅರ್ಥಃ ಅವಗಂತುಂ ಶಕ್ಯತೆ ಮಮ ಅನ್ವಯ ಏವ ಸ್ಪಷ್ಟಃ ನಾಭೂತ್ ಸಿ ಮುಖಾದ್ ವಾಚಃ ಅಗ್ನಿರಭಿದ್ಯತ ಅನ್ವಯ ಸ್ಪಷ್ಟಮಸ್ತಿ ಪಶ್ಚಾತ್ ಅನ್ವಯ ಸ್ಪಷ್ಟಮುಕ್ತಂ ಸಿ ನಾಸಿಕೆ ನಿರಭಿದ್ಯೇತಾಂ ನಾಸಿಕಾಭ್ಯಾಂ ಪ್ರಾಣಾದ್ವಾಯು ಇತಿ ದ್ವಿತೀಯಂ ವಾಕ್ಯಂ ಅನ್ವಯ ಸ್ಪಷ್ಟಮಸ್ತಿ ಕಿಂತು ಮಂತ್ರೆ ಸ್ಪಷ್ಟಂ ನಾಸ್ತಿ एतत् अहं किमुच्यते कंप्यूटर् मध्ये आदौ स्पष्टं कृत्वा अत एव उक्तं मया एकदा लिखित्वा तत् पुनः पठित्वा दोषान् परिमार्ज्य पुनः कृते सति स्पष्टं भवति अत्र पश्य तस्याभितप्तस्य अत्र अनन्तरं किमपि दीर्घ किमुच्यते रेखा लेखितव्या बिकास् तस्याभितप्तस्य इति सर्वैर्वाक्यैः योजनीयम् तस्याभितप्तस्य इति प्रत्येकेन वाक्येन योजनीयं प्रत्येकस्य वाक्यस्य आदौ ಏಕೆಂದರೆ ಅಭಿತಪ್ತಾತ್ ತಸ್ಮಾತ್ ಧ್ಯಾನ ಮಾಡಿರುವ ಅದರಿಂದ ಕಸ್ಮಾತ್ ವಿರಾಟ್ ಪುರುಷಾತ್ ತಸ್ಮಾತ್ ವಿರಾಟ್ ಪುರುಷಾತ್ ಅತ್ರ
इन्द्रियम् इन्द्रियाभिमानी देवता। किमपि आदौ सुषिरं जायते, सुषिरात् इन्द्रियं गोलकम् इत्युच्यते। गोलकं गोलकम् इत्युक्ते शरीरे कश्चन किमुच्यते गोलकं जायते। अन्ते शरीरे गोलकम् इत्युक्ते तत् सुषिरमेव, छिद्रमेव। विराट् पुरुषस्य शरीरे ध्यानानन्तरं कश्चन सुषिरं जायते, छिद्रं जायते, छिद्रात् इन्द्रियम् इन्द्रियाभिमानी, पुनः छिद्रम् इन्द्रियम् इन्द्रियाभिमानी देवता, छिद्रम् इन्द्रियम् इन्द्रियाभिमानी देवता, पुनः छिद्रम् इन्द्रियम् इन्द्रियाभिमानी देवता। एवं त्रयं अनेकशः जायते। एवम् अवगतं। पिण्डाकार विराट् पुरुषात् आदौ छिद्रम् इन्द्रियं तदभिमानी देवता। एतत्त्रयं किमुच्यते युगपदेव। यद्यपि तत्र सुषिरात् इन्द्रियम् इन्द्रियात् अधिष्ठानी देवता इति क्रमः उक्तः, तस्मादिति पञ्चमी उक्तः। तत्र पञ्चमी विभक्त्याः तस्मात् जायते इति भाति। आदौ सुषिरम् उत्पन्नं, सुषिरात् इन्द्रियम्, इन्द्रियात् अभिमानी देवता। इन्द्रियात् अभिमानी देवता भवति किम्? इन्द्रियानन्तरम् अभिमानी देवता न भवति। तथा कथनेन तथा पञ्चमी विभक्ति उच्यते, किन्तु सृष्टौ सुषिरम् इन्द्रियम् अभिमानी देवता, एतत्त्रयं युगपदेव जातम् इति अवगन्तव्यम् ಅಲ್ಲವೇ? ಈಗನೇ ಹೊಂದುತ್ತದಲ್ಲವೇ? ಸುಷಿರಂ ಟೈಮ್ ಆಯ್ತಾ ಏನು? ಓಕೆ, ಅಲ್ಲ, ಸುಷಿರಂ ತೇನ ಸಹ ಇಂದ್ರಿಯಂ ಇಂದ್ರಿಯೇಣ ಸಹ ತದಧಿಷ್ಠಾನ ದೇವತಾ ಏತತ್ರಯಮಪಿ ಅತಯೇವ ಏತತ್ರಯಂ ಏಕೀಕೃತ್ಯ ವಾಕ್ಯಂ ರಚನೀಯಂ। ಏತತ್ರಯಂ ಏಕತ್ರೈವ ಸ್ಥಾಪ್ಯ ಏಕಂ ವಾ ಅತಯೇವ ತಸ್ಯಾಭಿತಪ್ತಸ್ಯ इति वाक्यखण्डः प्रत्येकेन वाक्येन योजनीयः। अर्थवायिता भेदः? तस्याभितप्तस्य इति प्रत्येकस्य वाक्यस्य आदौ योजनीयः। अतएव तस्याभितप्तस्य इत्यनन्तरं दीर्घरेखां लिखित्वा मन्त्रं पश्य। मन्त्रे तस्याभितप्तस्य एतदनन्तरं दीर्घरेखां लिखित्वा मुखं निरभिद्यत यथाण्डं, तत्र किमपि अल्पविरामो वा अथवा सेमिकोलन् वा भवेत्। अल्पविराम काम, तथा मुखाद् वाक् वाचो अग्निः, तत्र फुल् स्टाप् भवेत्। ಅಂದರೆ ಈ ಏತತ್ರಯಂ ಏಕಂ ವಾಕ್ಯಂ ಭವೇತ್। ಮೂಲಮಂತ್ರೆ ಮುಖಂ ನಿರಭಿದ್ಯತ ಯಥಾಂಡಂ ತದನಂತರಂ ಮುಖಾತ್ ವಾಕ್ ವಾಚೋ ಅಗ್ನಿ। अनेन किं भवति? सुषिर उत्पत्ति, इंद्रिय उत्पत्ति, अधिष्ठान देवता उत्पत्ति, त्रयाणाम् उत्पत्तिः एकेन वाक्येन उक्तम्। द्वितीयं पश्चादन द्वितीयवाक्यं नासिके निरभिद्येतां। नासिका इति किं? नासिका इति छिद्रमत्र उच्यते। नासिके इति छिद्रे उच्यते। नासिके निरभिद्येतां छिद्रं, तच्छिद्रे नासिकाभ्यां प्राणः इति इन्द्रियम्, इंद्रियात् वायुदेवता, प्राणाद् वायुः। एतद् वाक्यम्। एतत्त्रयं मिलित्वा एकं वाक्यं। पुनः मंत्रे एव पश्य, अक्षिणे निरभिद्येताम्। अक्षिणे इति छिद्रे शेष किम्? छिद्रविशेष अस्तु। सो ततः अक्षिभ्यां चक्षुः इंद्रियं, चक्षुषः आदित्यदेवता। ಏತತ್ರಯಂ ಏಕಂ ವಾಕ್ಯಂ. ಅಂದರೆ ನಾನು ಮಂತ್ರದಲ್ಲಿ ಆ ವಾಕ್ಯ ವಿಭಾಗः सम्यक् न कृतः, यद्यपि अन्वये कृतः अन्वये यथा कृतः तदानुगुण्येन मन्त्रे कर्तव्यमासीत्। अनेन किं भवति? मन्त्रस्य पठनकाले एव अर्थबोधः सुखेन भवति। ಈಗ तस्याभितप्तस्य इति आदौ लिखित्वा तत् रेखां दत्वा अधः एवं वाक्यं लिखेत्। तेन किं भवति? एतन्मात्रं तस्याभितप्तस्य इति सर्वेण वाक्येन आदौ योजनीयं, वाक्यादौ योजनीयम्। अयं भागः सर्वेण वाक्येन वाक्यादौ योजनीयः।
तथा चेत् तस्याभितप्तस्य मुखं निर्विद्यता, तस्याभितप्तस्य नासिके निर्विद्येतां, तस्याभितप्तस्य अक्षिणे निर्विद्येतां, तस्याभितप्तस्य, एवं प्रत्येकेन वाक्येन वाक्यादौ योजनीयः. ಅಂದರೆ ಮಂತ್ರಂ ವಿ ಕಾಂಟ್ ಇಂಟರ್ಫಿಯರ್, ಬಟ್ ಅತ ಏವ ಆದೌ ಲಿಖಿತ್ವಾ ತತ್ ರೇಖಾಂ ದತ್ವಾ ಏವಂ ವಾಕ್ಯ ಕೃತೆ ಸ್ಪಷ್ಟೋ ಭವತಿ. ಅಲ್ಲವೇ? ಟೈಮ್ ಆಯಿತು. ಅನ್ವಯ ಸ್ಪಷ್ಟೋ ಅಸ್ತಿ. ಅನ್ವಯಂ ಪಠಾಮಿ, ಭಾಷ್ಯಂ ತು ಶ್ವಃ ಪಠಿಷ್ಯಾಮಃ. ನಾಸಿಕೆ ನಿರವಿದ್ಯೇತಾಂ ನಾಸಿಕಾಭ್ಯಾಂ ಪ್ರಾಣಃ ಪ್ರಾಣಾದ್ವಾಯುಃ. ಅಕ್ಷಿಣಿ ಇತ್ಯುಕ್ತೆ ತತ್ ಛಿದ್ರಂ ಇಂದ್ರಿಯಂ ದೇವತಾ. ಅಕ್ಷಿಣಿ ನಿರವಿದ್ಯೇತಾಂ ಅಕ್ಷಿಭ್ಯಾಂ ಚಕ್ಷುಃ ಚಕ್ಷುಷಃ ಆದಿತ್ಯಃ. ಕರ್ಣೌ ಇತ್ಯ ಶ್ರೋತ್ರಗೋಲಕೌ. कर्णौ इत्युक्ते श्रोत्रगोलकौ निलविद्येतां कर्णाभ्यां श्रोत्रं श्रोत्रेन्द्रियं श्रोत्राद्दिशः. एवं सर्वत्र गोलकम् इन्द्रियं तदभिमानी देवः एतत्त्रयम् उदपद्यत इति मया अत्र स्पष्टीकृतम् अन्वये. एवं त्वक् निरविद्यत. त्वक् इत्युक्ते एवमेव गोलकमेव, सुशिरमेव. त्वचो लोमानि लोमभ्यः ओषधिवनस्पतयः. हृदयं निरविद्यत. हृदयान् मनः मनसश्चन्द्रमा. नाभिः निरविद्यता. नाभ्या अपान मृत्युः. शिश्नं निरविद्यता. शिश्नाद्रेत. अत्र अक्षिणी इत्युक्ते कदाचित् सुशिरं वक्तव्यं, कदाचित् स्थानमात्रं वक्तव्यं. सुशिरम् इत्युक्ते छिद्रं नास्ति, कदाचित् स्थानमेव वक्तव्यं, स्थानमात्रम्. एवमुक्ते अर्थबोधः स्पष्टो भवति. भाष्यं श्वो पठिष्यावः. अर्थस्तु स्पष्टभूत् किम्? अस्तु. ओम शांति शांति शांति. आयतु.